अथ अष्टमोऽध्यायः। मैत्रेय उवाच सनकाद्या नारदश्च विबुर्हंसो रुणिर्यतिः नैते गृहान् ब्रह्मसुता ह्यावसुन्नूर्ध्वरेतसः वृषाधर्मस्य भार्यासीत् दम्भं मायां च शत्रुहन् असूता मिथुनं तत्तु निरितिर्जगृहे प्रजः ततो समभवल्लोभो निकृतिश्च महामते ताभ्यां क्रोधश्च हिंसा च यद्दुरुक्तिः स्वसा कलिः दुरुक्तौ कलिराधत्त भयं मृत्युं च सत्तम तयोश्च मिथुनं जज्ञे यातना निरयस्तथा संग्रहेण मयाख्यातः प्रतिसर्गस्तवानघ त्रिः श्रुत्वैत पुमान् पुण्यं विधुनोत्यात्मनोमलम् अथातः कीर्तये वंशं पुण्यकीर्तेः कुरुद्वः स्वायम्भुवस्यापि मनोर्हरिरंशांशजन्मनः प्रियव्रतोत्तानपादौ शतरूपापतेः स्तौ वासुदेवस्य कलया रक्षायां जगतः स्थितौ जाये उत्तानपादस्य सुनीतिः सुरुचिस्तयोः सुरुचिः प्रेयसे पत्युर्नेतरा यत्सुतो ध्रुवः एकदा सुरुचे पुत्रम् अङ्कमारोप्य लालयन् उत्तमं नारुरुक्षन्तं ध्रुवं राजाभ्यनन्दत तथा चिकीर्षमाणं तं सपत्न्यास्तनयं ध्रुवं सुरुचिः शृण्वतो राज्ञः शेषम् आहाति गर्विता न वत्स नृपतिर्धिष्ण्यं भवानारोढुमर्हति न गृहीतो मया यत्त्वं कुक्षावपे नृपात्मजः बालोऽसि वतनात्मानम् अन्यस्त्रीगर्भसंभृतं नूनं वेद भवान् यस्य दुर्लभेर्तेर्मनोरथः तपसाराध्य पुरुषं तस्यैवानुग्रहेण मे गर्भे त्वं साधयात्मानं यदिच्छसि नृपासनं मैत्रेय उवाच मातुः सपत्न्याः स्यादुरुक्तिविद्धः श्वशन् दण्डहतो यथा हि हित्वामिषन्तं पितरं सन्नवाचं जगाम मातुः प्ररुदन् सकाशं तं निश्वसन्तं स्फुरिताधरोष्ठं सुनीतिरुत्सङ्ग उधूय्य बालं निशम्य तत्पौरमुखान्नितान्तं सा विव्यथे यद्गदितं सपत्न्या सोत्सृज्य धैर्यं विललापशोक दावाग्निनादावलतेव बाला वाक्यं सपत्न्याः स्मरति सरोज श्रियादृशा बाष्पकलामुवाह दीर्घं श्वसन्ती व्रजिनस्य पारम् अपश्यति बालकमाह बाला मा मङ्गलं तात परेषु मंस्था भुङ्क्ते जनो यत्परदुःखदस्तत् सत्यं सुरुच्याभिहितं भवान् मे यद्दुर्भगाय उदरे गृहीतः स्तनेऽन्यवृद्धश्च विलज्जते यां भार्येति वा वोढुमिडस्पतिर्माम् आतिष्ठ तत्तात विमत्सरस्त्व मुक्तं समात्रापि यदव्यलीकम् आराधयाधोक्षजपादपद्मं यदिच्छसे ध्यासनमुत्तमो यथा यस्याङ्घ्रिपद्मं परिचर्य विश्व विभावनायत्तगुणाभिपत्तेः अजोध्यतिष्ठत् खलु पारमेष्ठ्यं पदं चितात्मश्वसनाभिवन्द्यं तथा मनुर्वो भगवान् पितामहो यमेकमत्यापरुदक्षिणैर्मखैः इष्ट्वाभिपेदे दुर्वापमन्यतो भौमं सुखं दिव्यमथापवर्ग्यं तमेव वत्साश्रयभृत्य वत्सलं मुमुक्षुभिर्मृग्य पदाब्जपद्धतिम् अनन्यभावे निजधर्मभाविते मनस्यवस्थाप्य वधस्व पूरुषं नान्यं ततः पद्मपलाशलोचनाद् दुःखच्छिदं ते मृगयामि कञ्चन यो मृग्यते हस्तगृहीतपद्मया श्रियेतरैरङ्गविमृग्यमाणया मैत्रेय उवाच एवं सञ्जल्पितं मातु राकर्ण्यार्थागमं वचः सन्नियम्यात्मनात्मानं निश्चक्राम पितुः पुरात् नारदस्तदुपाकर्ण्य ज्ञात्वा तस्य चिकीर्षितं स्पृष्ट्वा मूर्धन्यगगनेन पाणिना प्राह विस्मितः अहो तेजः क्षत्रियाणां मानभङ्गममृष्यतां बालोऽप्यमृदा धत्ते यत्समातुरसद्वचः नारद उवाच नाधुनाप्यवमानं ते सम्मानं वापि पुत्रक लक्षयामः कुमारस्य सक्तस्य क्रीडनादिषु विकल्पे विद्यमानेऽपि न य सन्तोषहेतवः पुंसो मोहमृते भिन्ना यल्लोके निजकर्मभिः परितुष्येत तस्तात् तावन्मात्रेण पूरुषः दैवोपसादितं यावद् वीक्षेश्वरगतिं बुधः अथ मात्रोपदिष्टेन योगेन वरुरुत्ससि यत्प्रसादं स वै पुंसां दुराराध्यो मतो मम मुनयः पदवीं यस्य निसङ्गेनोरुजन्मभिः न विदुर्मृगयन्तोऽपि तीव्रयोगसमाधिना अतो निवर्ततामेष निर्बन्धस्तव निष्फलः यतिष्यति भवान् काले श्रेयसां समुपस्थिते यस्य यद्दैव विहितं स तेन सुखदुःखयोः आत्मानं तोषयन् देहि तमसः पारमृच्छति गुणाधिकान्मुदं लिप्सेत् अनुक्रोशं गुणाधमात् मैत्रीं समानादन्विच्छेन् न तापैरभिभूयते ध्रुव उवाच सोऽयं शमो भगवता सुखदुःखहतात्मनां दर्शितः कृपया पुंसां दुर्दर्शोऽस्मद्विधैस्तु यः अथापि मे विनीतस्य शास्त्रं घोरमुपेयुषः सुरुच्या दुर्वचो बाणैर्न भिन्ने श्रयतेरिति पदं त्रिभुवनोत्कृष्टं
जिगीषोः साधुवर्त्म मे भूयस्मत्पितृभिर्ब्रह्मन् नप्येरप्यनधिष्ठितम् नूनं भवान् भगवतो योऽङ्गजः परमेष्ठिनः वितुदन्नटते वीणाम् हितार्थम् जगतोऽर्कवत् मैत्रेय उवाच इत्युदारितमाकर्ण्य भगवान् नारदास्तदा प्रीतः प्रत्याहतं बालम् सद्वाक्यम् अनुकम्पया नारद उवाच जनन्याभिहितपन्थाः स वै निःश्रेयसस्य ते भगवान् वासुदेवस्तम् भज तत्प्रणवात्मना धर्मार्थकाममोक्षाख्यम् य इच्छेत् श्रेय आत्मनः एकमेकहरिस्तत्र कारणम् पादसेवनम् तत्तात गच्छ भद्रम् ते यमुनायास्तटम् शुचि पुण्यम् मधुवनम् यत्र सान्निध्यम् नित्यदा हरेः स्नात्वानुसवनम् तस्मिन् कालिन्द्याः सलिले शिवे ऋत्वोचिनानि निवसन् नात्मनः कल्पितासनः प्राणायामेन त्रिवृता प्राणेन्द्रियमनोमलम् शनैर्व्यूढस्याभिध्यायेन् मनसा गुरुणा गुरुम् प्रसादाभिमुखम् शश्वत् प्रसन्न वदनेक्षणम् सुनासम् सुभ्रुवम् चारु कपोलम् सुरसुन्दरम् तरुणम् रमणीयाङ्गम् अरुणोष्टेषणाधरम् प्रणताशरणम् नृम्णम् शरण्यम् करुणाणवम् श्रीवत्साङ्गम् घनश्यामम् पुरुषम् वनमालिनम् शङ्खचक्रगदापद्मैरभिव्यक्तचतुर्भुजम् किरीटिनम् कुण्डलिनम् केयूरवलयान्वितम् कौस्तुभाभरणग्रीवम् पीतकौशेयवाससम् काञ्चीकलापपर्यस्तम् रसत्काञ्चननूपुरम् दर्शनीयतमम् शान्तम् मनोनयनवर्धनम् पद्भ्याम् नखमणिश्रेण्या विलसद्भ्याम् समर्चताम् हृत्पद्मकर्णिकाधिष्ण्यम् आक्रम्यात्मन्यवस्थितम् स्मयमानमभिध्यायेत् सानुरागावलोकनम् नियतेनैकभूतेन मनसा वरदर्शभम् एवम् भगवतो रूपम् सुभद्रम् ध्यायतो मनः निर्वृत्या परया तूर्णम् सम्पन्नम् न निवर्तते चप्यश्च परमो गुह्य श्रूयताम् मे नृपात्मज यम् सप्तरात्रम् प्रपठन् पुमान् पश्यति खेचरान् ॐ नमो भगवते वासुदेवाय मन्त्रेणानेन देवस्य कुर्याद्द्रव्यमयीम् बुधः सपर्याम् विविधैर्द्रव्यैर्देशकालविभागवेत् सलिलैः शुचिभिर्माल्यैर्वह्निर्मूलफलादिभिः शस्ताङ्कुराम् शुकैश्चार्चेत् तुलस्या प्रियया प्रभुम् लब्ध्वा द्रव्यमयीमर्चाम् शित्यम् वा दिशु वार्चयेत् आभृतात्मा मुनिः शान्तो यतवाङ्मितवन्यभुक् स्वेच्छावतारचरितैर् अचिन्त्य निजमायया करिष्यत्युतमश्लोकस्तध्यायेद्धृगयङ्गमम् परिचर्या भगवतो यावत्यः पूर्वसेविताः तामन्त्रहृदयेनैव प्रयुञ्जन्मन्त्रमूर्तये एवम् कायेन मनसा वचसा च मनोगतम् परिचर्यमाणो भगवान् भक्तिमत्परिचर्यया पुंसाममायिनाम् सम्यग् भजताम् भाववर्धनः श्रेयो दृशत्यभिमतम् यद्धर्मादिषु देहिनाम् विरक्तश्चेन्द्रियरतौ भक्तियोगेन भूयसा तम् निरन्तरभावेन भजेताद्धापि मुक्तये इत्युक्तस्तम् परिक्रम्य प्रणम्य च नृपार्भकः ययौ मधुवनम् पुण्यम् हरेश्शरणचर्चितम् तपोवनम् गते तस्मिन् प्रविष्टोऽन्तः पुरम् मुनिः अर्हितार्हणको राज्ञा सुखासीन उवाच तम् नारद उवाच राजन् किम् ध्यायसे दीर्घम् मुखेन परिशुष्यता किम् वा नरिष्यते कामो धर्मो वार्थेन संयुतः राजोवाच सुतो मे बालको ब्रह्मन् स्त्रैणेन करुणात्मना निर्वासितः 5 वर्षः सह मात्रा महान् कविः अप्यनाथम् वने ब्रह्मन् मास्मादन्तर्भकम् वृकाः श्रान्तम् शयानम् शुदितम् परिम्लान मुखाम्बुजम् अहो मे बत दौरात्म्यम् स्त्रीजितस्योपधारय योऽङ्कम् प्रेम्णारुरुक्षन्तम् नाभ्यनन्दमसत्तमः नारद उवाच मामाशुचः स्वतनयम् देवगुप्तम् विशाम्पते तत्प्रभावमविज्ञाय प्रावृङ्क्ते यद्यशो जगत् सुदुष्करम् कर्म कृत्वा लोकपालैरपि प्रभुः एषत्यचिरतो राजन् यशो विपुलयस्तव मैत्रेय उवाच इति देवर्षिणा प्रोक्तम् विश्रुत्य जगतीपतिः राजलक्ष्मीमनादृत्य पुत्रमेवान्वचिन्तयत् तत्राभिषिक्तः प्रयतस्तामुपोष्य विभावरीम् समाहितपरिचर दृश्यादेशेन पूरुषम् त्रिरात्रान्ते कपित्थः बदराशनः आत्मवृत्त्यनुसारेण मासम् निन्यर्चयन् हरिम् द्वितीयम् च तथा मासम् षष्ठे दिने त्रिपपर्णादिभिः शीर्णैः कृतन्नोऽभ्यर्चयत् विभुम् तृतीयम् चानयन्मासम् नवमे हनि अभक्ष्य उत्तमश्लोकमुपाधावत्समाधिना चतुर्थमपि वैमासम् द्वादशे हनि वायुभक्षोजितश्वासो ध्यायन् देवमधारयत् पञ्चमे मास्यनुप्राप्ते जितश्वासो नृपात्मजः ध्यायन् ब्रह्मपदैकेन तस्थौ स्थाणुरिवाचलः सर्वतो मन आकृष्य हृदीभूतेन्द्रियाशयम् ध्यायन् भगवतो रूपम् नाद्राक्षेत् किञ्चनापरम् आधारम् महदादीनाम्
प्रधानपुरुषेश्वरम् ब्रह्मधारयमाणस्य त्रयो लोकाश्च कम्पिरे यदैकपादेन स पार्थिवार्भकस्तस्थौ तदङ्गुष्ठनिपीडिता मही न नाम तत्रार्धमिभेन्द्रधिष्ठिता तरीव सव्येतरतः पदे पदे तस्मिन्नभिध्यायति विश्वमात्मनो द्वारं निरुध्य सुमनन्यया धिया लोकानिरुच्छ्वास निपीडिता भृशं स लोकपालाः शरणं ययुर्हरिं देवा ऊचुः नैवं विदामो भगवन् प्राणरोधं चराचरस्याखिल सत्त्वधाम्नः विदेहि तन्नो वृजिनाद्विमोक्षं प्राप्ता वयं त्वां शरणं शरण्यं। श्रीभगवानुवाच मा भैष्टबालं तपसो दुरत्ययान् निवर्तयिष्ये प्रतियात स्वधाम यतो इवः प्राणनिरोध आसीत् औत्तानपादिर्मयि सङ्गतात्मा। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां 4. स्कन्धे ध्रुवचरिते 8. अध्यायः। श्रीकृष्णार्पणमस्तु।